गीतं वदामः यावता सर्वे आगच्छन्ति है ना पठतु संस्कृतं वदतु संस्कृतं पठतु संस्कृतं वदतु संस्कृतं पठतु संस्कृतं वदतु संस्कृतं पठतु संस्कृतं वदतु संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि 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 पठतु संस्कृतं वदतु संस्कृतं पठतु संस्कृतं वदतु संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि ज्ञानवैभवं वेदवाङ्मयं ज्ञानवैभवं वेदवाङ्मयं ज्ञानवैभवं वेदवाङ्मयं ज्ञानवैभवं वेदवाङ्मयं लसति यत्र भवभयाप लसति यत्र भवभयाप हरि मुनिभिरार्जितम् लसति यत्र भवभयाप हरि मुनिभिरार्जितम् कीर्तिरार्जिता यस्य प्रणयनात् कीर्तिरार्जिता यस्य प्रणयनात् कीर्तिरार्जिता यस्य प्रणयनात् कीर्तिरार्जिता यस्य प्रणयनात् कालिदास बाण मुख्य कविभिः बाण मुख्य कविभिः व्यासि भासि कालिदास बाण मुख्य कविभिः व्यासि भासि कालिदास बाण मुख्य कविभिः पठतु संस्कृतं वदतु संस्कृतं लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि स्थानमूर्जितं यस्य मन्वते स्थानमूर्जितं यस्य मन्वते स्थानमूर्जितं यस्य मन्वते स्थानमूर्जितं यस्य मन्वते वाक्विचिन्तका हि वाक्षु वाक्विचिन्तका हि वाक्षु वाक्विचिन्तका हि वाक्षु यस्य वीक्ष मधुरताम् वाक्विचिन्तका हि वाक्षु यस्य वीक्ष मधुरताम् यद्विना जना नैव जानते यद्विना जना नैव जानते यद्विना जना नैव जानते यद्विना जना पठतु
संस्कृतम् वदत् संस्कृतम् लसत् संस्कृतम् चिरं गृहे गृहे च पुनरपि संस्कृतम् चिरं गृहे गृहे च पुनरपि नमो नमः। संस्कृतभाषायाः सम्भाषणस्य अभ्यासः अस्माभिः अस्य शिबिरस्य माध्यमेन क्रियते। कस्याश्चिदपि भाषायाः चत्वारि कौशलानि भवन्ति। सा या कापि भाषा भवतु तस्याः भाषायाः भाषणाय सम्भाषणाय चतुर्णां कौशलानाम् आवश्यकता भवति। एषां कौशलानां कश्चन विशिष्टः क्रमः अपि अस्ति, तन्नाम भाषासन्दर्भे अनेके विद्वांसः संस्कृतज्ञाः उक्तवन्तः भाष्यते इति भाषा, एकं भाषायाः लक्षणं सूत्रं वा। द्वितीयं यस्याः व्याकरणं सुनिश्चितं भवति सा एव भाषा, अन्या भाषा न। अन्याः यदि व्याकरणं सुनिश्चितं नास्ति तर्हि सा भाषा इति वक्तुं न शक्यते। यथा अत्र उत्तराखण्डे मण्डलद्वयम् अस्ति, गढ़वालमण्डलं कुमाऊमण्डलम् इति। तत्र गढ़वालमण्डले गढ़वाली इति काचित् भाषा उपभाषा अथवा बोली एवं जनाः वदन्ति। कुमाऊं क्षेत्रे कुमाऊनी, किन्तु तयोः द्वयोः भाषयोः व्याकरणं निश्चितं नास्ति। तत्र तयोः भाषयोः साहित्यम् अपि तथा न उपलभ्यते, नास्ति लिखितं। किन्तु वर्षेभ्यः जनाः व्यवहरन्ति, वदन्ति, शृण्वन्ति। एकम् उदाहरणम् एतत् यत् भाषा सम्भाषणेन आगच्छति, सम्भाषणेन। वयम् एकं द्वितीयम् उदाहरणम् अत्र सर्वेपि जानीमः, गृहे लघु बालकः भवति। बालकः सार्ध एकवर्षपर्यन्तं, डेढ़ वर्ष, अवगच्छति वा, सार्ध एकवर्षपर्यन्तं केवलं शृणोति, न वदति, केवलं रोदनं करोति अथवा सामान्य ध्वनिं निष्कासयति, किन्तु शब्दानाम् उच्चारणं न करोति। सार्ध एकवर्षस्य अनन्तरं सः शनैः शनैः वाक् शब्दानाम् उच्चारणं करोति। द्विवर्षीयः बालकः, द्विवर्षीयः बालकः त्रयाणां शब्दानां शब्दद्वयस्य वाक्यानि उच्चारयति। जल पानी दे दो, भूख लगी है दूध दे दो, मैं भी आऊंगा, नहीं हाँ ऐसा, चाचा जी मम्मा जी एवं प्रकार। बालकः, यः बालकः वदति, द्विवर्षीयः सार्धद्विवर्षीयः, सः तृतीये वर्षे यदा प्रविशति तदा सः भाषां व्यवहरति। भवान् प्रश्नं पृच्छति, सः तत् तं प्रश्नम् अवगत्य तस्य उत्तरं वदति। किन्तु यदा वयं वदामः यत् वाक्यं भवता उच्चारितं तद् लिखित्वा ददातु, तर्हि बालकः स्मरति। अथवा वयम् अत्र वाक्यं लिखामः, बालकं प्रदर्शयामः, वयं निर्देशामः भवान् एतत् पठतु, पठने अपि बालकः स्मरति, किन्तु बालकः भाषते, भाषणं करोति, वदति, शृणोति, वदति। तस्य कारणं किमस्ति, बालकः द्विवर्षपर्यन्तं केवलं श्रवणं कृतवान्। स्पष्टं? दो वर्ष तक केवल सुना। तस्य परिणामतः यदा द्विवर्षस्य अनन्तरं सपादद्विवर्षीयः बालकः
बालकः सार्ध द्विवर्षीयः बालकः भवति सः शनैः शनैः वाक्यानां रचनां करोति वाक्यानि वदति भाषायां प्रवीणः भवति यदि गृहे हिंदी भाषायाः वातावरणम् अस्ति तर्हि बालकः हिंदी भाषां वदति यदि आंग्ल भाषायाः वातावरणम् अस्ति तर्हि सः आंग्ल भाषां वदति यदि संस्कृत भाषायाः वातावरणम् अस्ति तर्हि बालकः संस्कृत भाषां वदति अथवा अन्य कापि भाषा या गृहे भाष्यते मात्रा पित्रा भगिनी भ्राता यत्र वदति बालकः ताम् एव भाषां वदति यदा तस्य द्विवर्षीय त्रिवर्षीयस्य बालकस्य विद्यालये प्रवेशः भवति विद्यालये प्रवेश समये अपि सर्वेपि बालकाः भाषां वदन्तः भवन्ति आपका नाम क्या है नाम बताएंगे पिताजी का नाम बताएंगे पुत्र निवासं करोति एवं छोटे-छोटे बात किंतु विद्यालयं गत्वा अध्यापकः लेखनी कथं तत्र गृहीतव्या तब हम सिखाते हैं एवं लेखनीं गृहीत्वा एवं ए ए इति तदा सः लेखनस्य आरम्भं करोति इदानीं अत्र एतद् मम कथनस्य अभिप्रायः आसीत् श्रवणं भाषणं पठनं लेखनं एते चत्वारि एतानि चत्वारि कौशलानि कस्यचिदपि भाषायाः संभाषणाय आवश्यकानि सन्ति तत्र निश्चितः क्रमः इति मया पूर्वं उक्तः सः क्रमः श्रवणं प्रथमं श्रवणं सम्यक् भाषणं तदनन्तरं तृतीयं पठनं प्रोक्तं चतुर्थं अस्ति लेखनं एषः क्रमः ऊर्ध्वक्रमः अत्र वयं संस्कृतभाषायाः छात्राः न स्मः अध्यापकाः अपि न वयं तु भिन्नभिन्न विषयाणां किन्तु भवन्तः यं कमपि विषयं पठन्तु यया कयापि भाषया पठन्तु सः भिन्नः विषयः जीवनस्य कृते तस्य आवश्यकता तत् किन्तु अनेन क्रमेण यदि वयं संस्कृतं पठामः तर्हि तत्र किमपि काठिन्यं नास्ति अस्ति वा काठिन्यम् अस्ति सरलं भवति अतः अत्र अस्मिन् उपक्रमे वयं किं कुर्मः अध्यापकः आगच्छति संस्कृतमाध्यमेन एव वदति तर्हि तेन किं भवताम् अत्र उपविष्टानां श्रवणसंस्कारः जायते शृण्वन्ति श्रुत्वा वदन्ति तर्हि भाषाया ज्ञानं भवति सामान्य व्यावहारिक भाषा पुनः एकः इतोपि पक्षः अत्र यः ध्यातव्यः कस्यास्ति भाषायाः हिन्दी भाषा भवतु आङ्ग्लभाषा भवतु संस्कृतभाषा भवतु भाषायाः रूपद्वयम् एकं रूपं व्यावहारिकं सामान्य व्यवहारे वयं यस्य रूपस्य प्रयोगं कुर्मः द्वितीयं रूपं साहित्यिकं रूपं हिन्दी भाषां वयं प्रतिदिनं प्रातःकालतः रात्रिपर्यन्तं पठामः किन्तु तस्याम् एव हिंदी भाषायां लिखितान् ग्रन्थान् लिखिताः कविताः पाठयितुम् अध्यापकस्य आवश्यकता भवति हिंदी हम बोल रहे जयशंकर प्रसाद भारतेन्दु हरिश्चंद्र मुंशी प्रेमचंद इत्यादि अन्य बड़े बड़े जब कवियों की हम बात करते हैं तो हिंदी में ही लिखा हुआ है किंतु समझ में मतलब उसको समझने के लिए थोड़ा सा ऐसा प्रयास करना पड़ता है तद साहित्यिकम रूपम घर में जो हम बोल रहे हैं सामान्य व्यवहार सरलम सरलम बदाम शुद्ध गाय का दूध दे दो एक फूल की माला चाहिए ऐसा बोलते हैं ना ये दोनों ही वाक्य व्याकरण की दृष्टि से अशुद्ध है कि नहीं बताइए ऐसा लोग व्यवहार में चलता है मुझे एक फूल की माला दे दो एक फूल की माला बन सकती है किंतु हम लाके माला उसको दे दो भावम अवगत्य भाव प्रधान किंतु यदा वयं लिखामः कहीं पर आप उपन्यास लिख रहे हैं नाटक लिख रहे हैं कहानी लिख रहे हैं कहीं चिट्ठी लिख रहे हैं तो वहां पर आप सोचेंगे ये कर्ता क्रिया कर्म उपसर्ग इत्यादि विशेषण विशेष से लगा करके वो भाषा ये सामान्य संस्कृत संभाषणं वयं अवगच्छामः अवगत्य संस्कृत भाषया यदा कुत्रापि अस्माकं कृते अवसरः लभ्यते चेत् तत्र प्रयोगं कर्तुं शक्नुमः इसका मतलब यह नहीं कि हम संस्कृत में एकदम प्रकांड हो गए संस्कृत तत्र वेदानां पक्ष वेद एक वेद वेद का पक्ष है ज्योतिष है दर्शन है न्याय है मीमांसा है साहित्य है तमाम अनेक अनेक विषय संस्कृत आयुर्वेदम योग एवं प्रकार बहुगुणा
तो संभाषणस्य कृते बोलने के लिए तत्र श्रवणस्य आवश्यकता, श्रवणस्य अनंतरम भाषणस्य आवश्यकता। इसलिए यहाँ पर सुनना, सुनाने का काम हम इधर आके बोलेंगे तो सुनेंगे, अनंतरम प्रश्न तदनंतर ये स्पष्ट होगी। अस्तु यः अस्माभिः यत् पठितं तस्य अनन्तरं अत्र केचन बिन्दवः सन्ति, तदाधारेण वयं शनैः शनैः अग्रे गच्छामः बहु सरलतया। यथा ह्यः अस्माभिः पठितं सः आसन्दः, सम्यक्, सः आसन्दः नाम्नः परिचयं तु सर्वे जानन्ति, परिचय कठिनं नास्ति। मम नाम प्रकाशः, मम नाम प्रकाशः, भवतः नाम किम्? नाम अभिषेकः। अभिषेकः, समीचीनम्। इदानीं हरि ओम् असेवेकः हंस भवन्तः, सः सुनीलः, सः बालकः, सः शिक्षकः, स्पष्टम्? सः शिक्षकः, तस्य नाम सुनीलः, सः शिक्षकः, तस्य नाम सुनीलः, कस्य नाम सुनीलः? तस्य नाम सुनीलः, तस्य नाम सुनीलः, तस्य नाम किम्? तस्य नाम सुनीलः, कस्य नाम सुनीलः? तस्य नाम सुनीलः, स्पष्टं भवति? सः देशभक्तः, तस्य नाम सुभाषः, कस्य नाम सुभाषः? तस्य नाम सुभाषः, तस्य नाम सुभाषः। सः शिक्षकः, तस्य नाम सुनीलः, कस्य नाम सुनीलः? तस्य नाम सुनीलः, स्पष्टम्? सा बालिका, सा बालिका, तस्याः नाम रमा, कस्याः नाम रमा? तस्याः नाम तस्याः नाम किम्? तस्याः नाम रमा, समीचीनम्। भवत्याः नाम किम्? मम नाम मीनाक्षी। मीनाक्षी, सा बालिका, सा का? सा बालिका, सा बालिका, सा बालिका, समीचीनम्। सा बालिका, तस्याः नाम मीनाक्षी, कस्याः नाम मीनाक्षी? तस्याः नाम मीनाक्षी, तस्याः नाम किम्? तस्याः नाम मीनाक्षी। सा शिक्षिका, तस्याः नाम मीनाक्षी, कस्याः नाम मीनाक्षी? तस्याः नाम मीनाक्षी, स्पष्टम्? इदानीम् एतस्य अभ्यासाय वयम् अत्र कानिचन वाक्यानि सन्ति, एतस्य आधारेण षष्ठी विभक्तेः अभ्यासं कुर्मः। दशरथः, तत्र दृश्यते वा? अशमन्तो दशरथः शिवः बिन्दुसारः एवं वाक्यानि सन्ति, मध्ये पुत्रः पिता, पूर्वं पुत्रः इति आधारेण दशरथस्य पुत्रः रामः, कस्य पुत्रः रामः? दशरथस्य पुत्रः कः? शिवस्य पुत्रः कः? स्त्रीलिङ्गे एतत् पुल्लिङ्गे आसीत्, इदानीं स्त्रीलिङ्गे।
अत्र सामान्यतः सीता इति लिखितं तु तर्हि सीतायाः इति एवं प्रकारेण याः इति योजनीयम् अत्र यथा एतत् पदमस्ति शब्दः सीता सीता याः षष्ठी एव भवति यथा राम आसीत् राम रामस्य सीतायाः सीतायाः पतिः रामः कस्याः पतिः रामः सीतायाः पतिः रामः सत्यभामायाः पतिः कः सत्यभामायाः पतिः कृष्णः सुभद्रायाः पतिः अर्जुनः सुभद्रायाः पतिः अर्जुनः सुनीता नगरम
पुल्लिंगवत् यथा पुल्लिंगे तथैव नगरं नगरस्य जलं जलस्य फलं फलस्य भवनं भवनस्य भवनस्य पत्रं पत्रस्य वर्णं वर्णस्य पुस्तकं पुस्तकस्य पुस्तकस्य समयमस्ति इदानीं पुस्तकं पुस्तकस्य पुस्तकस्य गृहं गृहस्य नगरं नगरस्य नगरस्य मित्रं मित्रस्य मित्रस्य फलं फलस्य फलस्य समयमस्ति यत् अस्माभिः अत्र प्रदर्शितम् आसीत् एवमेव इदानीं वयं लक्षशः वाक्यानां निर्माणं कर्तुं शक्नुमः लक्षशः कोटिशः सीमा नास्ति कापि वाक्यरचना यदा वृक्षः तत्र अस्ति तत्र वृक्षः अस्ति इति एकं वाक्यं वृक्षस्य नाम भिन्नभिन्ननामानि भवन्ति वृक्षस्य नाम निम्बवृक्षः आम्रवृक्षः जम्बीरवृक्षः कदलीवृक्षः एवं प्रकारेण स्पष्टं पुरुषः सः पुरुषः तस्य नाम महेशः सा महिला तस्याः नाम सीता सा गृहिणी तस्याः नाम सुभद्रा एवं प्रकारेण भिन्नभिन्नवाक्यानि वयं रचयितुं शक्नुमः एतस्य अभ्यासस्य आवश्यकता अस्ति कश्चित् एकः उत्थाय वदति वा स्वेच्छया एकः उत्थाय कश्चित् कः वदति कः वदिष्यति भवान् भवान् अस्तु भवान् दशरथस्य पुत्रः रामः शिवस्य पुत्रः गणेशः बिन्दुसारस्य पुत्रः अशोकः वसुदेवस्य पुत्रः कृष्णः रामस्य पुत्रः लवः भीमस्य पुत्रः घटोत्कचः समीचीनं समीचीनं शुद्धम् एषः उक्तवान् ततः कोऽपि अविनाशी भवति वदति कृष्णस्य पिता है वसुदेव अशोकस्य पिता है बिन्दुसार गणेशस्य पिता है शिव रामस्य पिता है दशरथ रामस्य पिता दशरथ महोदय एतत् लेखनी अस्ति लेखन्याः वर्णं रक्तवर्णम् अस्ति लेखन्याः वर्णं रक्तवर्णम् यदि मम पार्श्वे रक्तलेखनी वदति लेखन्याः वर्णः कः कः वर्णः लेखन्याः वर्णः रक्तः करांशुकस्य वर्णः श्वेतः एवं अस्तु कूपी कूपी अस्ति कूपी अस्ति कूपी अस्ति वा आम् कूपी अस्ति कूपी अस्ति वा आम् कूपी अस्ति अवगच्छति कूपी कूपी अस्ति न अवगच्छति तालः वा आम् तालः अस्तु पुरुषः वा आम् पुरुषः महिला वा न पुरुषः स्पष्टम् पुष्पं पुष्पं वा आम् पुष्पं फलं वा आम् पुष्पं स्पष्टम् अस्तु युवकः वा आम् युवकः वृद्धः वा न युवकः समीचीनं युवकः वा न प्रौढः दन्तकूर्चः दन्तकूर्चः अस्ति किमस्ति दन्तकूर्चः अस्ति दन्तकूर्चः अस्ति वा
इदानीम् अत्र किं योजनीयमस्ति एषा मम लेखनी एषा लेखनी एषा मम लेखनी सा भवतः लेखनी सा कस्य लेखनी सा सुनीलस्य लेखनी सा शिक्षकस्य लेखनी इदानीम् आसन्दः आसन्दः एषः मम आसन्दः सः शिक्षकस्य आसन्दः सः कस्य आसन्दः एषः कस्य आसन्दः अपना अपना आसन्द एषः मम आसन्दः सः शिक्षकस्य आसन्दः सः तस्य आसन्दः सः तस्याः आसन्दः स्पष्टं भवति इदानीं परस्परं एकवारं वार्तां कुर्मः वेरी गुड
शीघ्रगीतम् अस्ति मनसा सततं स्मरणीयम् एकवारं पश्यतु पत्रेण पदसंस्कृतग्रन्थे नीचे एकं गीतमस्ति शीघ्रगीतं मनसा सततं स्मरणीयं सर्वेभ्यः पश्यन्ति किम् एकवारम् अहं गायामः मनसा सततं स्मरणीयम् अस्ति कूपी अस्ति
समीचीन। कोशः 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 अस्ति धनं नास्ति। कोशः अस्ति धनं नास्ति। अस्तु इदानीं चषकः चषकः अस्ति किमस्ति चषकः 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 अस्ति जलं नास्ति दुग्धं नास्ति सम्यक् फलरसः नास्ति किमस्ति चषकः समीचीनं हाँ चषकः चषकः अस्ति इदानीं अत्र पश्यन्तु चषकः अस्ति किमस्ति चषकः अस्ति जलम् अस्ति अस्ति जलम् अस्ति चषकः अस्ति समीचीनं निष्पक्षं भवति आम् इदानीम् अस्माकं किं इदानीं किमस्ति अत्र तालः अस्ति दन्तकूर्चः अस्ति चमसः अस्ति विद्युत्कोशः विद्युत्कोशः अस्ति अस्ति करदीपः अस्ति कुत्र अस्ति अन्यत्र करदीपः कुत्र अस्ति नास्ति अत्र नास्ति करदीपः अत्र नास्ति सिक्तवर्तिका अस्ति किमस्ति सिक्तवर्तिका अस्ति नाणकं नाणकम् अस्ति नाणकम् अस्ति रूप्यकं नास्ति किमस्ति नाणकम् अस्ति रूप्यकं नास्ति पुस्तकम् अस्ति पत्रिका नास्ति पुस्तकम् अस्ति पत्रिका नास्ति लेखनी अस्ति वर्णलेखनी अस्ति मसि नास्ति न लेखनी अस्ति मसि नास्ति मसि इत्युक्ते लेखनी अस्ति यथा यानम् अस्ति तैलं नास्ति यानम् अस्ति तैलं नास्ति कोशः अस्ति रिक्तकोशः कोशः अस्ति अस्तु अस्ति किं किम् अस्ति किं किं नास्ति इति शिक्षकः अस्ति आसन्दः अस्ति ध्वनिवर्धकयन्त्रम् अस्ति वक्रदीपः अस्ति श्वेतपट्टः अस्ति मार्जकः अस्ति वर्णलेखनी अस्ति आम्रवृक्षः नास्ति अध्यापकः अस्ति वृद्धः नास्ति अस्ति नास्ति इदानीम् अस्माकं पार्श्वे अनेकवस्तूनि सन्ति किं किम् अस्ति किं किं नास्ति इति वयं वदामः यथा महोदयस्य पार्श्वे उपनेत्रम् अस्ति लेखनी अस्ति अङ्गुलीयकम् अस्ति घटी अस्ति पत्रकम् अस्ति पुस्तकम् अस्ति स्यूतः नास्ति स्यूतः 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 अनन्तरं यस्मिन् अत्र इत्युक्ते धनं स्थापयामः तर्हि धनस्यूतः सम्यक् अस्ति धनं स्थापयामः पृष्ठे स्थापयति खलु धनस्यूतः गजनं स्यूतः धनस्यूतः तर्हि किं किम् अस्ति इति वदन्तु शीघ्रं किं भवतः पार्श्वे किं किम् अस्ति धनस्यूतः अस्ति समीचीनम्
अस्ति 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 नास्ति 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 अस्ति अस्ति नास्ति नास्ति इदानीं पुष्पं पुष्पं अस्ति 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 नास्ति वा नास्ति समीचीनम् अस्तु इदानीं किमस्ति कश्चित् अतिथिः आगच्छति तर्हि वयं तस्य सत्कारं कथं कुर्मः इदानीं पश्यतु भवान् नमो नमः महोदय नमो नमः आगच्छन्तु स्वागतम् अस्तु अस्तु धन्यवादः जलम् आवश्यकम् आम् जलम् आवश्यकम् जलं स्वीकरोतु धन्यवादः इतोपि आवश्यकम् आम् इतोपि आवश्यकम् स्वीकरोतु इतोपि आवश्यकम् आम् इतोपि आवश्यकं मास्तु पर्याप्तं नास्ति मास्तु मास्तु स्वागतं नास्ति अवगच्छन्ति इत्युक्ते अत्र किमस्ति सर्वप्रथमं नमो नमः स्वागतं स्वागतं आगच्छतु आगच्छतु उपविशतु उपविशतु जलम् आवश्यकम् जलम् आवश्यकम् आम् जलम् आवश्यकम् स्वेदः आगच्छति आम् जलम् आवश्यकम् स्वीकरोतु धन्यवादः स्वागतम् इतोपि आवश्यकम् आम् किञ्चित् इतोपि आवश्यकम् स्वीकरोतु धन्यवादः इतोपि आवश्यकम् मास्तु पर्याप्तम् मास्तु पर्याप्तम् धन्यवादः स्वागतम् सम्यक् अस्ति धन्यवादं यदि कश्चित् इत्युक्ते सः धन्यवादः इति वदति चेत् स्वागतं कः वदिष्यति अहम् अहं धन्यवादं वदामि चेत् सः स्वागतं वदति तर्हि अत्र एकवारं वयम् उच्चारयामः नमो नमः नमो नमः आवश्यकम् आवश्यकम् आम् आवश्यकम् आम् आवश्यकम् इतोपि आवश्यकम् इतोपि आवश्यकम् मास्तु मास्तु पर्याप्तं पर्याप्तम् धन्यवादः धन्यवादः स्वागतं स्वागतं सम्यगस्ति आम् इदानीं ह्यः अस्माभिः एकवचनं पठितम् अद्य वयं बहुवचनस्य अभ्यासं कुर्मः यथा सः बालकः सः कः समीचीनं कः सः विद्युत् कोशाः
विद्युत्कोशा ए विद्युत्कोशा दे के ए विद्युत्कोशा के ते ए विद्युत्कोशा समीचीनम ते चषकाः ते के ए चषकाः के चषकाः ते चषकाः चषकाः के ए चषकाः सम्यक् अस्ति अत्र आसन्दाः आसन्दः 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 के आसन्दाः के आसन्दाः के आसन्दाः सम्यक् अस्ति अत्र वृक्षाः सन्ति ते वृक्षाः ते वृक्षाः अश्वाः ते वृक्षाः अश्वाः ते अश्वाः सम्यक् अस्ति बालकाः ते बालकाः गायकाः ते गायकाः नायकाः ते नायकाः खलनायकाः ते खलनायकाः चालकाः ते चालकाः वाचकाः ते वाचकाः गायकाः ते गायकाः नर्तकाः ते नर्तकाः क्रीडकाः ते क्रीडकाः चौराः ते चौराः सज्जनाः ते सज्जनाः देशभक्ताः ते देशभक्ताः कुम्भकाराः ते कुम्भकाराः स्वर्णकाराः ते स्वर्णकाराः एवं प्रकारेण अध्यापकाः शिक्षकाः यावन्तः शब्दाः सन्ति पुल्लिङ्गस्य तत्र यथा रामः सः बालकः बालकः बालकौ बालकाः ते बालकाः ते रामाः ते शिक्षकाः ते अध्यापकाः ते आचार्याः एवं स्पष्टं भवति इदानीम् एकः कश्चित् भवतः नाम किं भवान् सौरभः समीचीनं भवतः नाम सौरभः ते के के दन्तकूर्चाः ते दन्तकूर्चाः उपविशतु ऋषभः ते के ते ताल साधु समीचीनं स्पष्टं भवति इदानीं स्त्रीलिङ्गस्य तत्र संस्कृते एकः श्लोकः अस्ति मातृवत् परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः समीचीनम् अतः सर्वाः नार्यः महिलाः मातृरूपाः इति मातृशक्तये नमः इति वयं वदामः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्ते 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 नमो नमः सर्वं कण्ठस्थो सा महिला सा का सा महिला समीचीनम् महिला समीचीनं पृष्ठे काश्चन भगिन्या लिखन्ति बहु अधिकं लेखनं यदि कुर्वन्ति चेत् भाषायाः सोपानेषु चतुर्थं सोपानं लेखनं लेखनस्य कार्यम् अनन्तरम् इदानीं केवलं श्रुत्वा भाषणं करणीयम् ताः महिलाः ताः काः ताः महिलाः ताः काः महिलाः काः समीचीनं स्पष्टं भवति पेटिका सा पेटिका सा का सा पेटिका ताः पेटिका पेटिकाः समीचीनं सोमनम्
इदानीं नर्तकी सा नर्तकी सा नर्तकी सा नर्तकी सा का सा नर्तकी ताह नर्तक्यः नर्तकी नर्तक्यः यथा देवी देव्यः सरस्वती सरस्वत्यः नदी नद्यः पार्वती पार्वत्यः पार्वत्यः तत्र आसीत् पार्वत्याः षष्ठी अत्र प्रथमा बहुवचनं भवति नर्तक्यः नर्तकी नर्तक्यौ नर्तक्यः नदी नद्यौ नद्यः द्रोणी द्रोण्यौ द्रोण्यः सरस्वती सरस्वत्यौ सरस्वत्यः देवी देव्यौ देव्यः सम्यक् अस्ति नर्तक्यः ताः नर्तक्यः ताः काः चमसः
चषके अस्ति चषकः हस्ते अस्ति चषकः कुत्र अस्ति चषकः हस्ते अस्ति हस्ते अस्ति हस्तः कोशे अस्ति हस्तः कुत्र अस्ति प्रावारके अस्ति कोशः कुत्र अस्ति प्रावारके अस्ति वा वस्त्रे अस्ति कोशः वस्त्रे अस्ति वस्त्रं कुत्र अस्ति शरीरे अस्ति शरीरं कुत्र अस्ति कक्षे अस्ति प्रकोष्ठे अस्ति भवने अस्ति शरीरं कक्षे अस्ति कक्षः कुत्र अस्ति भवने अस्ति भवनं कुत्र अस्ति IIT परिसरे भवनं IIT परिसरे अस्ति IIT कुत्र अस्ति उडुपि नगरं कुत्र अस्ति हरिद्वारे अस्ति हरिद्वारं कुत्र अस्ति उत्तराखण्डं कुत्र अस्ति भारतं कुत्र अस्ति एशियायां एशिया कुत्र अस्ति विश्वं कुत्र अस्ति ब्रह्माण्डे सम्यक् अस्ति एवं समीचीनं स्पष्टं भवति अत्र किमस्ति सप्तमी इत्यस्य कृते आधारः आधारोधिकरणम् एवं वदन्ति यस्य वस्तुनः यः आधारः तत्र सप्तमी यथा हस्तः हस्ते अस्ति हस्तस्य आधारः द्वितीयः हस्तः हस्तः हस्ते अस्ति हस्तः कोशे अस्ति हस्तस्य आधारः कोशः एवम् इदानीम् अग्निपेटिका अग्निपेटिका उत्पीठिकायाम् अस्ति अग्निपेटिका कुत्र अस्ति उत्पीठिकायाम् अस्ति अग्निपेटिका अग्निपेटिका उत्पीठिकायाम् अस्ति अग्निपेटिका हस्ते अस्ति अग्निपेटिका तत्र अस्ति चषके जलम् अस्ति जलं कुत्र अस्ति चषके जलम् अस्ति जलं चषके अस्ति दशके किमस्ति जलं दशके अस्ति समीचीनं पुष्पं पुष्पं दशकः दशके पुष्पं अस्ति पुष्पं हस्ते अस्ति पुष्पं वाटिकायां अस्ति पुष्पं उद्याने अस्ति कथा पुस्तके अस्ति कथा कुत्र अस्ति यमुनोत्री मंदिरं कुत्र अस्ति यमुनोत्री मंदिरं उत्तराखंड समीचीनं तो एवं प्रकारेण वयं तत्र सप्तम्याः प्रयोगं अत्र पश्यन्तु पत्रके पुस्तकं स्यूते अस्ति पुस्तकं कुत्र अस्ति पुस्तकं स्यूते अस्ति फलं कुत्र अस्ति फलं वृक्षे अस्ति घटी कुत्र अस्ति घटी वृक्षे अस्ति आपणः कुत्र अस्ति आपणः वृक्षे अस्ति फलं कुत्र अस्ति फलं वृक्षे अस्ति जलं कुत्र अस्ति जलं वृक्षे अस्ति जलं वृक्षे अस्ति समीचीनम् एतत् पुल्लिङ्गे आसीत् इदानीं स्त्रीलिङ्गस्य वाक्यानाम् उच्चारणं कुर्मः पुष्पं वाटिकायाम् अस्ति पुष्पं कुत्र अस्ति पुष्पं वाटिकायाम् अस्ति आभरणं कपाटिकायाम् अस्ति आभरणं कुत्र अस्ति आभरणं वाटिकायाम् अस्ति वस्तु कुत्र अस्ति वस्तु पेटिकायाम् अस्ति औषधं कुत्र अस्ति औषधं पेटिकायाम् अस्ति आभरणं जानन्ति आभूषणं आभरणं आभूषणं कपाटिकायाम् अर्थात् तत्र
गृहे भवति तत् अन्यः कोऽपि भवत्याः किं सोनाली प्रश्नम् अनुभवति अस्तु दीर्घीकारम् अर्थात् मषि मषि लेखनी लेखनी लेखन्यां वाटिका याम याम इति योजनीयम् अग्रे यथा षष्ठी एकवचने तत्र यथा वाटिका वाटिकायाः इति अस्माभिः तत्र उक्तमासीत् या अत्र याम याम इति योजनीयं यथा लेखनी एकीका ई हटा करके ई निष्कास्य आधा न याम लेखन्यां आशां पूर्त्यां समय अस्ति समीचीन अस्तु सम्यक् अस्ति इदानीम् अहं चिन्तयामि एतदेव कुर्मः एकां कथाम् इदानीं वयं शृणुमः तथा पूर्वं तस्य अहं तत्र गच्छामि अहं तत्र गच्छामि अहं पठामि अहं लिखामि अहं हसामि अहं वदामि ओम नमः शिवाय अहं क्रीडामि अहं गायामि अहं लिखामि अहं खादामि अहं पिबामि अहं क्षिपामि अहं नयामि अहं खादयामि अहं उपविशामि अहं उत्तिष्ठामि अहं चलामि सम्यक् अस्ति इदानीं भवान् गच्छतु आगच्छतु पठतु लिखतु वदतु मम नाम सुनीतः क्रीडतु अस्तु भवान् ऋषि उत्तिष्ठतु उपविशतु मीनाक्षी उत्तिष्ठतु उपविशतु भवान् आगच्छतु गच्छतु उपविशतु सम्यक् अस्ति एवं प्रकारेण किमस्ति तत्र लोट् लकारः आज्ञा ह्यः अस्माभिः केवलं गच्छति आगच्छति पठति लिखति हसति खादति पिबति वदति नयति आनयति क्षिपति उपविशति एवम् आसीत् केवलं लट् लकारः इत्युक्ते वर्तमानकालः इदानीं उत्तमं कुरुते अहं गच्छामि अहम् आगच्छामि अहं पठामि अहं लिखामि अहं हसामि अहं नयामि अहम् उपविशामि अहम् उत्तिष्ठामि अहं क्षिपामि अहं प्रेषयामि अनन्तरम् आज्ञा आज्ञार्थः शब्दार्थः ओम् उत्तिष्ठतु नाम वदतु अभिषेक उपविशतु उत्तिष्ठतु उपविशतु सम्यक् एवं तत्र आदेशः आज्ञा आज्ञान्तकपदानां प्रयोगः हरि ओं नमो नमः आगच्छतु उपविशतु गच्छतु अहं गच्छामि एवं स्पष्टं भवति इदानीम् एकां कथां वयं शृणुमः एकः काकः अस्ति कः अस्ति एकः काकः अस्ति सः चतुरः अस्ति एकः काकः अस्ति सः चतुरः अस्ति सः त्रसितः अस्ति स्पष्टं भवति जलम् इच्छति किमिच्छति अत्र पश्यति जलं नास्ति अत्र पश्यति जलं नास्ति सर्वत्र पश्यति जलं नास्ति अनन्तरं सः घटं पश्यति घटे किञ्चित् जलम् अस्ति काकः चिन्तयति सः पाषाणखण्डम् आनयति घटे क्षिपति जलम्
उपरि आगच्छति जलम उपरि आगच्छति काकः जलम पिबति संतुष्टः भवति संतुष्टः भवति तृप्तः भवति तृप्तः भवति गच्छति कथा समाप्ता भाषा अपि सरला कथा अपि सरला सर्वे अवगतवन्तः काठिन्यं तु नाभवत् समीचीनं तर्हि अहम् अद्यतन अत्र समापयामः एकता मन्त्रं पठित्वा वयं इतः गमिष्यामः एकता मन्त्रस्य अत्र यः छन्दः अस्ति किञ्चित् शनैः शनैः वदामः बहु समीचीना प्रार्थना एषा यम वैदिका मंत्र दृशः पुराणा यम वैदिका मंत्र दृशः पुराणा इन्द्रं यमं मातरिश्वान माहु इन्द्रं यमं मातरिश्वान माहु वेदान्तिनो निर्वचनीयमेकं वेदान्तिनो शब्देन विनिर्दिशन्ति शब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन् शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन्निति बौद्ध जैना बुद्धस्तथार्हन्निति बौद्ध जैना सत्री अकालेति च सिक्ख संतः सत्री अकालेति च सिक्ख संतः शास्तेति केचित् प्रकृति कुमारः शास्तेति केचित् प्रकृति कुमारः मातेति पितेति भक्त्या स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः सा